श्री शिवाय गुरवे, श्री शिवाय गुरवे नमः। శ్రీ విశ్వనాథ సుప్రభాతం. శ్రీ మంచిరాల పురనామక నవ్య కాశీ వాసోత్సుకాయ పరివార సమాగతాయ గోదావరీ చిరతపఃఫలితాగమాయ శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. భద్రాద్రి రామకృత బాంధవ బంధురాయ లక్ష్మీ నృసింహ తా సఖితా ముహుః ఆదృతాయ శ్రీ పట్టిశేశ్వర సుతీక్షణ కౌతుకాయ శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. శ్రీ మంచిరాలపుర భక్త నిజ చిరప్రగాఢ కాంక్షానుకూల ఫలదాన విశారదాయ నారాయణీ హృదయ పద్మ దివాకరాయ శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. కాశ్యాం యజంతి సకల అపి దేవతాస్తాః క్షేత్రాణి తీర్థనిచయా ఇతి ప్రసిద్ధం. శ్రీమంచిరాలపురచాపి తథా విధాయ శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. విష్ణుస్సఖా శిఖరిణీ నయనే సదేశా శక్తిస్సుతౌ తవ గణేశ్వర శక్తిబాణౌ ఏవం హి షణ్మత సమీహిత సారాశీః శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. భక్తాస్తవాంశ ధృతలోకసమగ్రభారాः సారాస్తవైవ బహురూప దశావతారాः భక్తిః కరోతి తవ శంకర కం చ కం వా శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. పృథ్వీ జలాగ్ని గగనానిల పుష్పవంతః యజ్వేతి చాష్టవిధమూర్తిః అసి ప్రభో త్వం విశ్వం త్వదర్థమణిదర్పణబింబరూపం శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. అస్మిన్ ప్రభాతసమయేఖిల దేవతాత్మా దేవస్త్రయీ తనురసావశ్రీ కర్మసాక్షి. అస్మిన్ ప్రభాతసమయే అఖిల దేవతాత్మా దేవస్త్రయీ తనురసావపి కర్మసాక్షి ఛిందన్ తమో నిమిషమేషముదేతి భాస్వాన్ శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. త్వామద్వయం చ పరమం చ విభుంతురీయం విశ్వేశ్వరేశ్వరం ఇహ బ్రువతే హి వేదాః దేవాస్త్వదంఘ్రినిరతా న భవంతి ఖేవా శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. మృత్యుంజయస్త్వమసి శంకరకాలకాలः త్వాం అంబరాంబరమితి ప్రణమంతి లోకాः సర్వజ్ఞ ఈశ్వర మహేశ్వర సూర సర్వరూపిన్ శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. జీవా వయం హి పశవः పతిరీశినస్త్వం బద్ధాः పునః శివ దురత్యయమాయయా తే ముక్తిర్వినా తవ కృపాంచ కథం భవేన్నః శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. సర్వాపరాధతిమిరం పరిహాయ దూరం సర్వాణి తాని దురితాని విధూయ భూయః నః పాలయేతి హి పునః పునరద్దనాన్ నః శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. శంభో మహేశ శివ శంకర శూలపాణే సర్వజ్ఞ సర్వా భవా శాశ్వత చంద్రమౌళే భాసఃపతే పశుపతే గిరిజాపతే తే శ్రీ విశ్వనాథ భవతే భవ సుప్రభాతం. శ్రీ వెంకటేశ్వర సుప్రభాతం. శేషాద్రితుంగశిఖరా సుగమే శ్రితానాం అస్మింశ్చ వస్తు మనసే శిరసే సురాణాం పద్మావతీ సహిత ఏవ సుఖాగతాయ శ్రీ వెంకటేశ్వర విభో తవ సుప్రభాతం. లోకస్య దుర్భర శిరోభర వారణాయ సంసార సార కదళీవన వారణాయ. भक्तात्मसारससरोवरचारणाय श्रीवेङ्कटेश्वर विभो तव सुप्रभातम्। बालेति विष्णुरिति कैरपि वा कुमारः सर्वज्ञ एष इति कैः बहुधा आत्मभक्तैः संस्तूयमान जगदेश शुभप्रदातः श्रीवेङ्कटेश्वर विभो तव सुप्रभातम्। त्वन्नेत्रम् एकमखिलस्य हि सुप्रभातम् अन्यैश्च चित्रमिह भास्वति तच्च सायं देहप्रभा सकलदुष्कृतकालरात्रिः श्रीवेङ्कटेश्वर विभो तव सुप्रभातम्। मध्याह्नदीप्तिरविकोटिसहस्रभासिन् राकाशशाङ्कशतकोटिमृदुप्रहासिन् भक्तोकशुद्धहृदयेषु तथाधिवासिन् श्रीवेङ्कटेश्वर विभो तव सुप्रभातम्। श्रीवासवी सुप्रभातम्। वैश्वान्वया अमृतपयोनिधि कन्यकात्वम् आर्यान्ववाय हिमपर्वतकन्यकात्वं वाणीव वासि विनतस्य जगस्य कात्वं मातर्नमांसि तव वासवि सुप्रभातं। चिद्वह्निकुण्डजनितापि च चन्द्रिकास्त्वं त्वद्वह्निकुण्डनिलया अपि च भास्वती त्वं दूराजदुर्मत तमः परिहारिणी हारिणी त्वं मातर्नमांसि तव वासवि सुप्रभातं। सर्वार्यवंशजनुषां कुलदेवता त्वं त्वत्पादभक्तजनतासुरनैशिकी त्वं सिद्धिस्त्वमेव विधिविष्णुमहेश्वराणां मातर्नमामि तव वासवि सुप्रभातम्। त्वं कन्यकापि युवती जरतीति मन्ये को देवी देवय यत् कथितुं न शक्तः विश्वं तवैव वपुषः परमं प्रभातं मातर्नमांसि तव वासवि सुप्रभातं। त्वं कन्यकापि युवती जरतीति मन्ये को देवि देवय यत् कथितुं न शक्तः विश्वं तवैव वपुषः परमं प्रभातं मातर्नमांसि तव वासवि सुप्रभातम्। आयुर्निरामय सुखान्वयकारिणी त्वम् ऐश्वर्यभोगशुभसन्ततिदायिनी त्वं चिन्तामणिस्त्वमसि सितभक्तराजेः मातर्नमांसि तव वासवि सुप्रभातम्। स्तोत्रम्। अहितं विहितं हितवत् अहितं हितवद्विहिते विहितं हि मया अहितं हितवद्विहितं हि मया विहितं च कृतं विहितेति विहितेतरवत् जहित तद्विहितेतरकृच्चित्तं महितं तव पदभजनं देहि। शिवाद्वितीयं द्वितीयरहितं हितं नतानां नतार्तिहरणं रणन्मणिगणं गणेश्वरजनिं जनिं शिवानां शिवं भजामि। ररधीधृतधरं धराधरधरं ररधीधृतधरं धराधरकरं कराञ्चितमृगं मृगाङ्कशिरसं रसाहितरधरं धराधरं चरं चराचरहरं हरं नमामि। कदलीदलस्थजलवच्चलाचलं गिरिशृङ्गजातझरवत् पतापतं ननु जीवनं च नवयौवनं ततः स्मरसंहरं स्मरहरं कृपाकरं ररध्रीतरधरं धराधरकरं कराञ्चितमृगं मृगाङ्कशिरसं रसाधरधनं धरं धराधरचरं चराचरहरं हरं नमामि। मरिमा भवेद्धि जनिमा यदा तदा हरिमाणमङ्ग कुरु मा वृथा ततः हरमानमेव हरिमानमेव वा सरिमानसे न हरा मानमप्रभुम्। अणिमादिभूतिमहिमातिभासिताः महिता वसन्ति भुवने हि कोटिशः हरमेव अमराः वदन्ति ते हरमेव याहि शरणं कृपाकरं। भरिमानितान्तभरमादधिते आदधाति ते द्रडिमाद्रप्रयाति सकलात् अपि इन्द्रियात् लघुडं बिभर्षि च वपुश्च कम्पते शरणं व्रजस्व हरमीश्वरं परम्। हिमगिरिनन्दिनि तव पदकमले भ्रमति परं मम चित्तभ्रमरः भ्रमरापि त्वं पदबन्धुतया न मनसि चास्मै सकरोषि तृषम्। पञ्चाक्षरपुरसञ्चितलीलं पञ्चेन्द्रियदुर्लभतमरूपं पञ्चमनिस्वన विपञ्चीकलकलमाकलये। पादभजन। ओंकार पद्म सरसीरतराजहंसे वेदान्तगह्वरचिरिष्णुमृगाधिनाथौ एतच्चराचरजगत्स्थितिपुष्पवन्तौ श्रीविश्वनाथ भवते चरणौ चरणं प्रपद्ये। ज्योतिर्मयोपनिषदन्तरसाररूपौ गौरीकराब्जमृदुभावगुणाभिरूपौ सूर्येन्दुमण्डलकुचाङ्कितगन्धगन्धौ श्रीविश्वनाथ चरणौ शरणं प्रपद्ये। वेदान्तदिव्यमणिभोग सदा चिरिष्णु भक्तोह सर्वविधताप निराकरिष्णु मौनीन्द्रचित्तसहसी समलङ्करिष्णु श्रीविश्वनाथचरणौ शरणं प्रपद्ये। वेदान्तदिव्यमणिभोग सदाचिरिष्णु भक्तोह सर्वविधितापरनिराकरिष्णु मौनीन्द्रचित्तसरसी समलङ्करिष्णु श्रीविश्वनाथचरणौ शरणं प्रपद्ये। मृत्युग्रवक्त्रपरिमर्दनसम्भविष्णु अन्वेषणार्थ क्रिरूप चिरिष्णु विष्णु जिष्णुत्रयी विमलमूर्धसु विश्वजिष्णु विश्वविष्णु श्रीविश्वनाथचरणौ शरणं प्रपद्ये। मृत्युग्रवक्त्रपरिमर्दन सम्भविष्णु अन्वेषणार्थ गिरिरूपचिरिष्णु विष्णु जिष्णुत्रयी विमलमूर्ध्निषु विश्वजिष्णु विष्णु श्रीविश्वनाथ चरणौ शरणं प्रपद्ये। चत्रध्वजाब्जहलः कार्मुकसिंहचक्र मत्स्याङ्कुशा असनि सुधाकलसीः दधानौ रेखाच्छलेन नमतामिहा तान् ददानौ श्रीविश्वनाथ शरणौ शरणं प्रपद्ये। रक्ताम्बुजोदर विभासमाभावस्तात् अधस्तात् रक्ताम्बुजोदर विभासमभावस्तात् श्वेताम्बुजाततुलितापधश्चोपरिष्टात् वृक्षोपमैरपि सखैः जितवृक्षनाथौ श्रीविश्वनाथ चरणौ शरणं प्रपद्ये। मत्स्यावतार रुचिराङ्कस्थलावधिष्णु अवधात् कूर्मावतार मथुरावपि चोपरिष्टात् उन्नम्रपौत्ररुचिमादिकिरे व्युहन्तौ श्रीविश्वनाथचरणौ शरणं प्रपद्ये। मत्स्यावताररुचिराङ्कतलावधस्तात् कूर्मावतारमथुरावपि चोपरिष्टात् उन्नम्रप्रोत्ररुचि। आदिगिरेः वहन्तौ श्रीविश्वनाथ चरणौ शरणं प्रपद्ये। पञ्चास्य भोगि भोगभोगभीरूपौ मायाहिरण्यकशिपूग्रनृसिंहरूपौ रामौ समङ्कित परस्पर दिव्यचापौ श्रीविश्वनाथ चरणौ शरणं प्रपद्ये। वेदत्रयी विहितसुक्रमभावयोगात् त्रैविक्रमं श्रुतिविहितं पदमादधानौ बोधोज्ज्वलौ सततफुल्लमनब्जकृष्णौ श्रीविश्वनाथचरणौ शरणं प्रपद्ये। मृत्युञ्जयाञ्जयौ प्रणतदत्तविभानिजानुभावौ संसारसागरसमुत्तरणैकनावौ सर्वश्रुतिस्मृतिसमीहितलक्ष्यभावौ श्रीविश्वनाथचरणौ शरणं प्रपद्ये। मृत्युञ्जयौ प्रणतदत्तनिजानुभावा संसारसागरसमुत्तरणैकनावौ सर्वश्रुतिस्मृतिसमीहितलक्ष्यभावौ श्रीविश्वनाथ चरणौ शरणं प्रपद्ये। दण्डकं। शिव शिव महादेव आर्या तपस्सत्त्वदीक्षा परीक्षामिषा ब्रह्मचारिन् सदा ब्रह्मचारिन् त्रिलोकाभिपालिन् त्रिमूर्त्यादिशालिन् त्रिशूलिन् कपालिन् कपर्धिन् खलार्दिन् खलार्थिन् जगद्भद्रदायिन् सीताभीष्टदायिन् प्रदातः प्रचेतः सुचेतः प्रवद्धिन् प्रवत्थिन् दुषश्चक्रवर्तिन् दुषश्चक्रवर्तिन् वृषेन्द्राधिरोहिन् शशाङ्कप्रदाहिन् जगद्रोहि मोहिन् हुदन्तर्विकासिन् चिदात्मप्रकाशिन् भजच्चित्तवासिन् नगाधीशधन्विन् अयं दानकालः त्वं दानपात्रं भवानेव दाता त्वदन्यं न याचे भवद्भक्तिमेकां स्थिरां देहि मह्यं कृतार्थोऽस्मि तस्मात् कृपाशीलसिन्धो नमद्दत्तपाळी भवत्कृतस्तोत्रसिन्धो लसद्गौतमीतीरवासात्मबन्धो प्रसन्नाळिबन्धो सतीप्राणबन्धो पिता त्वं त्वमेवासि माता त्वमेवासि माता पते सर्वभर्ता गतिर्म्यस्ति नान्यत्। महादेव शम्भो महादेव शम्भो पुनस्ते पुनस्ते नमस्ते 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 नमः। మంగళాష్టకం. శ్రీమంచిరాల నిగమావాసినే నిత్యభాసినే విశాలాక్షి సమేతాయ విశ్వనాథాయ మంగళం. అఖండ గౌతమీతీరవిహారసకేళినే అన్నపూర్ణా సనాథాయ విశ్వనాథాయ మంగళం. అనంతగుణకళ్యాణహితవే భవసేతవే మృత్యుంజయాయ రుద్రాయ విశ్వనాథాయ మంగళం. నాథాయ నాథనాథాయ అనాది నిధనాయతే నారాయణీ సనాథాయ విశ్వనాథాయ మంగళం. కళ్యాణగుణశీలాయ కైవల్యప్రదాయినే కళ్యాణమయగాథాయ విశ్వనాథాయ మంగళం. శూలినే దురితారణ్యకీలినే చక్రపాలినే వ్యాళయజ్ఞోపవీతాయ విశ్వనాథాయ మంగళం. వైయాఘ్రచర్మచేలాయ వయ్యాళోత్తరవాసనివాససే వియన్నదీకపర్దాయ విశ్వనాథాయ మంగళం. కపర్దమయ గోకర్ణ గోకర్ణామరసింధవే వయ్యాససూత్రమూలాయ విశ్వనాథాయ మంగళం. హైతవీరనారాధ్య భారతీ శివపాదయోః మృదుభావసమమహాభోగ భజతాం లేలిహానహతాం.